क्रियन्ते हर्निशं मया दासोऽयमपि मां मत्वा क्षमस्व न जानामि विसर्जनं पूजां च जानामि क्षम्यतां परमेश्वरि मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि यत्पूजितं मया देवि परिपूर्णं तदस्मै अपराधशतं कृत्वा जप्यं ते चोच्चे यां गतिं सम्मानपूर्तिं नतां ब्रह्मादयसुरा सापराधोऽस्मि शरणं प्राप्तास्मान् जगदम्बिके इदानीमनुगम्यं यथेच्छसि तथा कुरु अज्ञानात् विस्मृतिभ्रान्त्या यन्यून् मदिगं गतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्माता सच्चिदानन्दविग्रहे गृहाणाचार्यां प्रीत्या प्रसीद परमेश्वरी अति गुह्या गोपीतं गृहाणास्पदं सिद्धिर्भवतु मे देवी सदा सुरेश्वरी। बैठ जाओ, अभी समाप्त नहीं हुई से अंतिम दो गाना सुन लो। बैठ जाओ, आप मन के प्यार और माया।